सौंदर्य लहरी शिवे चरुंगा राद्र तदितर जने उस्ता न परा तरोषा गंगायाम गिरीश चरिते विस्मय वति अरायुभ्यो भीता तरसि रुह सौभाग्य जननी तकीशो स्मरेते मयी जननी दृष्टि सणाभ्युतईव पक्षी ददती पुरा प्रशमरस विद्रा वनफले इमे नेत्रे गोत्रा ने गोत्र धरपतीकुलोत्तस कलिके तवा तवाकर्णाक्रष्ट विलासं कलयतह। विभक्त्रैवर्णिम् व्यतिकरितलीलाञ्जनतया विभाति त्वन्ने तयमिद मीशानदयिते पुनः सृष्टुम् देवान् द्रुहिण हरिरुद्रानुपरतान् रजःसत्त्वम् बिभ्रत्तम इति गुणाना त्रयमिव पवित्रीकर्तृम् नः पशुपति पराधीन पशुपतिपराधीनहृदये दयामित्रैर्नेत्रैरृणधवलश्यामरुचिभिः नदः शोणो गङ्गा तपनतनयेति ध्रुवममुम् त्रयाणाम् मुपनयसि सम्भेद मनघम् निमेषोन्मेषाभ्याम् प्रलयमुदयम् याति जगति तवे त्याहु संतो धरणीधर राजन्य तनये तदुन्मेषा जात जगदित मशेषम प्रलयत परीत्रातुं शंके परिरता निमेषास्तव दृशः तवा पर्णे कर्णे जपनयन पैशुन्य चकिता नीलि यन्ते तो ये नियतम निमेशाः शफरिकाः यम च श्रीर्बद्धच्च दपुटकवाटं कुवलयम् जहाति प्रत्युषे निशिच विघटय प्रविशति द्रषाद्रागीयस्य दरदलित पीलोत्पल कृचा दवीयंसं दीनम् ಸ್ನಪಯ ಕೃಪಿ ಶಿವೆ ಅನೇನಾ ಧನ್ಯೋತಿ ನೇ ಆನಿ ವನೆ ವೇ ತಮಕರ ಅರಾಲಂ ತೆ ಪಾಳಿ ಯುಗಲಮಗರಾಜನೇ ನಾ ಮಾಧ್ ಕುಮಶರ ಕೋದಂಡುತಕ तिरश्चीनो यत्र श्रवणपथमुल्लङ्घ्य विलसन् पाङ्गव्यासाङ्गो दिशति शरसन्धानदिषणाम् पुरद्गण्डाभोग प्रतिफलित ताटङ्कयुगलम् चतुश्चक्रम् मन्ये तव मिदं मन्मथ रथम् यमारुह्य दृह्य तव महावीरो महावीरोमारः प्रथमपतये तज्जितवते तरस्वत्याः सूक्तिर्मृतलहरिकौशल हरिः पिबन्त्याः शर्वाणि श्रवणचुलुकाभ्या मगिरलम् चमत्काराश्लाघा चलित शिरसः कुण्डलगणो झनत कारई स्तारई ही माचष्ट युवते